कार्यसिद्धिमन्त्रम्। अञ्जनागर्भसम्भूतम् अग्निमित्रस्य पुत्रकं नमामि रामदूतं सर्वकार्यसिद्धये। त्वमस्मिन् कार्यनिर्योगे प्रमाणम् हरिसत्तमा हनुमन् यत्नमास्ताय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमसिं कार्यनिर्योगे प्रमाणं हरिसात्तम हनुमान् यत्नमक्ष दुःखस्य कार्यसिद्धिमन्त्रम्। अञ्जनागर्भसम्भूतम् अग्निमित्रस्य पुत्रकं नमामि रामदूतं सर्वकार्यसिद्धये। अञ्जनागर्भसम्भूतम् अग्निमित्रस्य पुत्रकं।